यज्ञ इज्यो महेज्यश्च यज्ञ इज्यो महेज्यश्च क्रतुस्सत्रं सतां गतिः क्रतुस्सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सर्वज्ञो ज्ञानमुत्तमं यज्ञ इज्यो महेज्यश्चक क्रतुस्सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो मनोहरो जितक्रोधो वीरबाहुर्विदारणः वीरबाहुर्विदारणः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः रत्नगर्भो धनेश्वरः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः यज्ञ इज्यो महेज्यश्चक क्रतुस्सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः